समन्विता माणिक्यमकुटाकारा जानुद्वयविराजिता इन्द्रगोपा परिक्षिप्ता स्मरतूनाभजङ्गिका गूढगुल्पा कूर्मपृष्ठा जयिष्णु नमणिमञ्जीरा मण्डिता श्रीपदाम्बुजा चिन्तामणि युवान्तस्था पञ्चब्रह्मासना स्थिता महापद्माटवीसमरमध्यस्था कामाक्षी कामदायिनी देवर्षीगणसङ्गाता स्तूयमानात्मवैभवा वणपत्करी समारूढा सिन्दूरागदसेविता अश्वरूढा वाग्वादिनी वामकेशी वाग्निमण्डलवासिनी सन्ताप्ता समालादानचन्द्रिका तरुणीतापशिरे करसरूपिणी स्वात्मानन्दल विभूता भट्टमानसांसिका कामेश्वरा प्राणनारी कृतज्ञा कामपूजिता शृङ्गाररस सम्पूर्णा जया जालान्तरा स्थिता कोट्यन्दुमण्डलवासिनी रमायागा क्रमाराध्यपिता सत्यव्रता निरुपमा निर्वाण सुखदायिनी नित्यषोडाशिकारूपा श्रीकण्ठार्धशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृति ललितोपासि तत्परा प्रातस्नात्वा विधानेन स्वति राजराजेश्वरी बाला श्यामला ललिता दशा गंगा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दशा सर्वमंगल मांगल्ये शिवे। ఇప్పుడు ఏంటంటే 10th కొంచెం ముందు స్టార్ట్ అయింది.